हनुमानञ्जना सूनुर्वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव सीता सन्देशहारकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् न भयं विद्यते तस्य सर्वत्र विजयी भवेत् मारुतिः पाण्डवो भीमो गदापाणिर्वृकोदरः कौन्तेयः कृष्णदयितो भीमसेनो महाबलः जरासन्धान्तको वीरो दुःशासनविनाशनः 12 नामानि भीमस्य नियतः पठन् आयुरारोग्यमैश्वर्यमरिपक्षक्षयं लभेत् पूर्णप्रज्ञो ज्ञानदाता मध्वोध्वस्तदुरागमः तत्त्वज्ञो वैष्णवाचार्यो व्यासशिष्यो यतीश्वरः सुखतीर्थाभिधानश्च जितवादी जितेन्द्रियः आनन्दतीर्थसन्नाम्नामेवं 12 जपेत् लभते वैष्णवीं भक्तिं गुरुभक्तिसमुद्भवाम् इति अवतारत्रयस्तोत्रम्।